परिगतं शुष्कं दीर्घाङ्गं काललोचनं महाकालं शनिं शम्भुं त्रिपुरारिं त्रिलोचनं महोग्रं क्रूरकर्माणं देवदेवं शनिश्चरम् एवं ध्यात्वा ततो देवी स्तोत्रमेतत्पठेत् सदा कालरूपिन् नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वरार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषाधिमहाकल्पकालरूपं च भैरवम् मृत्युञ्जयं महाकालं नमस्यामि शनीश्वरम् दातारं सर्वभव्यानां भक्तानामभयङ्करम् मृत्युञ्जयं महाकालं नमस्यामि शनीश्वरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनम् मृत्युञ्जयं महाकालं नमस्यामि शनीश्वरम्